ओम मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र अजन्तपुल्लिङ्गप्रकरणे भवामः। प्रकरणस्यास्य एकपञ्चाशः पाठः अथवा एकपञ्चाशत्तमः पाठः अस्माकं क्रमे गतपाठः सम्पन्नः। तस्मिन् पाठे अस्माभिः पद्दन्नोमासन्नषसन्यूषन् दोषन्यकिञ्चिन्नदन्नासञ्चस्प्रभृतिषु इति सूत्रप्रसङ्गे केचन विचाराः क्रियमाणाः वर्तन्ते। एतत् सूत्रकारणेन कश्चन णत्वविचारः अस्माकं पुरतः उपस्थितः वर्तते। णत्वविचारकारणेन तत्र स्थानिवद्भावस्यापि तत्र सम्बन्धः उपस्थितः कश्चन वर्तते। स्थानिवद्भावस्यापि कश्चन प्रसङ्गः तत्र उपस्थितः वर्तते। तत्र विशिष्य रसाभ्यां नोणः समानपदे इति सूत्रे अस्माभिः अस्ति विमर्शः क्रियमाणः। तत्र नाम यूषन् अस् अर्थात् शस् इत्यवस्थायां षकारोत्तरवर्ती यः अकारः तस्य अल्लोपो नः इत्यनेन लोपः क्रियते। तत्र सः अकारः यः स्थानीभूतः स्थानिवद्भावं तत्र आदेशे अर्हति। नाम एषः आदेशः स्थानिवद्भावं प्राप्नोति इति। आदेशः लोपादेशः। तथा यदि तर्हि तत्र रसाभ्यां नोणः समानपदे इत्यनेन सूत्रेण णत्वमेव न स्यात्। कुतः? अकारव्यवधानात्। यतः रसाभ्यां परतः अव्यवहितः एव नकारः अपेक्षितः। तादृशस्य नकारस्य णत्वं भवति इति तत्र उच्यते। व्यवहितः यदि तर्हि तु अटकुवाङ्नुं व्यवायेपि इत्यनेन णत्वं भवितुम् अर्हति। परन्तु तत्र पूर्वपक्षिणा आक्षिप्तं यद्भोः स्थानिवद्भावः केन इति चेत् अचः परस्मिन् पूर्वविधौ इत्यनेन। कथं? तस्य तु अत्र प्रवृत्तिरेव नास्ति। तत्र परनिमित्तः अजादेशः स्थानिवत् स्यात् पूर्वत्वेन दृष्टस्य विधौ कर्तव्ये इति तस्य अर्थः। तर्हि तस्य परनिमित्तः अजादेशः एषः वर्तते, परन्तु ततः पूर्वं यः कोऽपि विधिः अत्र न क्रियमाणः वर्तते खलु। तस्मात् पूर्वं षकारः अस्ति, तस्य कः वा विधिः भवता अथवा किं वा कार्यं तस्य षकारस्य तं षकारमादाय भवद्भिः क्रियमाणं वर्तते। शुद्ध्युपासे इत्यादिषु धकारस्य द्वित्वं यथा। अतः स्थानिवद्भाव एव नात्र प्राप्नोति। तर्हि कुतः भवता शङ्क्यते? तर्हि तत्र उच्यते, भोः सत्यं, परन्तु स्थानिवद्भावस्य अत्र प्राप्तिः अस्ति। तत् कथमिति चेत् भाष्ये पूर्वस्मादपि विधौ स्थानिवद्भावो भवति। अतः परस्मिन् पूर्वविधौ इत्यत्र पूर्वत्वेन दृष्टस्य विधौ कर्तव्ये तत् सत्यं, परन्तु स्थानिभूतादजः परत्वेन दृष्टस्य नाम पूर्वस्मात् परत्वेन दृष्टस्य विधौ कर्तव्ये अपि तत्र
स्थानिवद्भावः उच्यते। एवं खलु। अतः अत्र तथा स्थितिः वर्तते। अत्र परनिमित्तः अजादेशः यः वर्तते, लोपः, परं निमित्तीकृत्य खलु सः जातः वर्तते, शसं निमित्तीकृत्य। तस्मात् पूर्वं यः षकारः, तस्मात् परतः यः नकारः अथवा स्थानीवद्भावं प्राप्तवान् यः लोपादेशः, तस्मात् परतः वा यः विद्यमानः नकारः, तस्य स्थाने णत्वविधिः कर्तव्यः वर्तते। अयं च पक्षः भाष्यसम्मतः वर्तते। एवं खलु। नाम अचः परस्मिन् पूर्वविधौ इति सूत्रे भाष्ये एव तत्र स्थानिभूतात् अचः पूर्वस्मात् परस्य विधौ अजादेशः स्थानिवद् इति, नाम स्थानिवद् भवति इति पक्षः अपि भाष्ये स्थितः वर्तते। सोऽपि एकः पक्षः वर्तते। केषाञ्चित् तत्र उदाहरणानां लक्ष्याणां च साधनाय सोऽपि कश्चन पक्षः भाष्ये आश्रितः दृश्यते। अतः तद्दृष्ट्या प्रकृते आदेशः स्थानिवद्भावं प्राप्नोति, तेन अकारेण व्यवधानं भवति षकारनकारयोर्मध्ये। षकारनकारयोर्मध्ये यदि अकारेण व्यवधानम् उत्पन्नं स्यात् तर्हि रसाभ्यां नोणः समानपदे इत्यनेन सूत्रेण अत्र णत्वं वक्तुं न शक्यते। यदि एतं पक्षम् आश्रित्य वयं प्रवर्तामहे, कं पक्षमाश्रित्य? पूर्वस्मादभिविधौ तत्र परस्य पूर्वस्मादपि परस्य विधौ कर्तव्ये। तत्र स्थानिभूतात् अचः पूर्वत्वेन दृष्टस्य विधौ कर्तव्ये इति उच्यते स्म। अधुना स्थानिभूतात् अचः पूर्वस्मात् परस्य विधौ कर्तव्ये इति अर्थः भाष्ये यः पक्षान्तरध्वनितः अर्थः, तमर्थमादाय अत्र अकारः स्थानिवद्भावं प्राप्नुवन्नस्ति। अतः कथं वा रसाभ्यां नोणः समानपदे इत्यनेन सूत्रेण अत्र षत्वं स्यात् वक्तुम् इत्युच्यते। अयं पूर्वपक्षः एव अस्माभिः उपस्थापितः आसीत् गतपाठे। गतपाठस्य अन्ते व्याख्यायाः च पङ्क्तिः इत्थम् आसीत्। एवञ्चात्र लोपादेशस्थानिभूतात् अकारात् पूर्वः यः षकारः तस्मात् परस्य नकारस्य णत्वविधौ लोपस्य स्थानिवद्भावे सति अकारेण व्यवधानात् षात्परत्वाभावात् कथं णत्वं कथं स्यात् इत्यतः आह। अतः तत्र उच्यते इति। एवं खलु। किं मूले पश्यन्तु। पूर्वस्मादपि विधौ स्थानिवद्भावः इति पक्षे तु, नाम भाष्ये अचः परस्मिन् पूर्वविधौ इत्यत्र योऽयं पक्षः उक्तः अपरः पक्षः इति, तस्मिन् पक्षे तु कथयति अड्व्यवाये इत्येवात्र णत्वं, नाम अड्व्यवायेऽपि अर्थात् अट्कुप्वाङ्मं व्यवायेऽपि इत्यनेन सूत्रेण एव प्रकृते णत्वं भवति इति अस्माभिः ज्ञातव्यम्। यतः स्थानिवद्भावेन मध्ये अकारः लब्धः भविष्यति।
अतिदेशः सः केवलः तावदेव, वस्तुतः तत्र सः दृश्यते इति नास्ति। प्रयोगस्तु यूष्णः इत्येव, न तु यूषणः। युष्णः इति अकाररहितः एव प्रयोगः, परन्तु स्थानिवद्भावेन तत्र अतिदेशमवाप्य यः लोपः जातः सः अवत् सम्पद्यते, अकारवत् सम्पद्यते। तथा चेत् अस्तु, शतकोटिदरिद्राणाम् अनन्तकोटि उपायाः। अस्माकं सविधे बहवः उपायाः वर्तन्ते शब्दानां व्याख्यानाय। एतेन न चेत् अपरेण साध्यताम्। अट्कुवाङ्नुं व्यवायेपि इति अस्ति अस्माकं सविधे सूत्रं, तेन सूत्रेण साध्यताम्। तेन सूत्रेण अत्र णत्वम् उच्यताम्। अकारः अटि अन्तर्भवत्येव, अतः तस्य स्थानिवद्भावेन लब्धश्चेदपि तेन व्यवधानेन सत्यपि णत्वं तु दुर्वारं, णत्वं तु भविष्यत्येव। तदेव कथयन्नस्ति। अड्व्यवाये मूलपङ्क्तिं पश्यतु। अड्व्यवाये इत्येव अत्र णत्वं स्यात्। सम्यक्। आम्, अस्याः पङ्क्तेः आरम्भात् प्रागेव अस्माभिः, प्राक्तनः भागः एव अस्माभिः तत्र गतपाठे पठितः। अयञ्च 51 पाठः आसीत्, इदानीं तावत् 52 पाठः अथवा 52तमः पाठः अजन्तपुल्लिङ्गप्रकरणस्यास्य अत्र भवति आरब्धः। एवं खलु? तर्हि तदेव नाम अट्कुवाङ्नुं व्यवायेपि इत्यनेन एव भोः अत्र णत्वसिद्धिः भवितुम् अर्हति। क्लेशो नास्ति। अयं पक्षः अपि यदि स्वीक्रियमाणः वर्तते प्रकृतेः, तथापि क्लेशो नास्ति इति अग्रे कथयति। व्याख्यातारं पश्यन्तु। पक्षे तु इत्यादिना मूले उक्तं खलु, इति पक्षे तु कोऽभिप्रायः एवं वक्तुम्? अस्य पक्षस्य अनित्यत्वं सूचितं। नाम अयं पक्षः नित्यतां न भजते, सर्वत्र प्रवर्तते इति नास्ति। तर्हि अत्रापि एतेन प्रवर्तनीयमेव इति नास्ति। तथापि सोऽपि पक्षः वर्तते, तं पक्षमादायापि यदि चिन्तनं कुर्मः तर्हि अपि प्रकृते णत्वमार्गे या कापि बाधा नास्ति। णत्वं तु अर्हत्येव भवितुम्। उक्तम् अनित्यत्वं सूचितं कथयति। तर्हि इदानीम् अग्रे पुनः अत्र विशिष्टः विचारः आरब्धः वर्तते। तन्नाम अस्य पक्षस्य अनित्यत्वे इदानीं युक्तिः, प्रामाण्यं, ज्ञापकं वा उच्यमानं वर्तते। तदिदानीम् अवधानेन श्रोतव्यम्। एतावत्पर्यन्तं यदि अवधानेन श्रुतं तर्हि अग्रिमोऽपि विचारः निश्चयेन एव बुद्धौ भवति तत्र प्रविष्टः। अस्य पक्षस्य अयं पक्षः भाष्ये एव उक्तः, किञ्च अस्य पक्षस्य भाष्यप्रामाण्यमादाय एव इदानीं तत्र अनित्यत्वं प्रतिपाद्यमानं वर्तते। अनित्यत्वे अपि ऋषेः उक्तिः एव तत्र प्रमाणं भवति। तर्हि तत्र उच्यते, अत एव नाम अस्मादेव नाम अयं पक्षः अनित्यः इति कृत्वा एव प्रविगणय्य, एवं खलु, प्रविगणय्य इति भाष्ये प्रयुक्तं सङ्गच्छते। नाम अयं पक्षः अनित्यः इति कृत्वा एव प्रविगणय्य इति प्रयोगः भाष्ये यः उक्तः ल्यबन्तः, कथं ल्यबन्तः भवति तत्तु अग्रे द्रक्ष्यते। इति यद् उदाहरणम् अथवा इति यत् प्रयुक्तं भाष्ये तच्च सङ्गच्छते, एवं खलु।
नाम प्रविगणय्य इति भाष्यप्रयोग एव अस्य पक्षस्य, कस्य पक्षस्य, पूर्वस्माद्विधौ स्थानिवद्भावः, अस्य पक्षस्य अनित्यत्वं ज्ञापयति इत्यर्थः। एवं खलु? तत् कथं तदग्रे इदानीं प्रतिपाद्यमानं वर्तते। तदर्थं प्रविगणय्य इत्यस्य रूपसिद्धिः अस्माभिः सम्यक् ज्ञातव्या वर्तते। सम्यक् अग्रे कथयति, चुरादौ तदेव प्रविगणय्य इत्यस्य रूपसिद्धिविषये कथ्यते। भवन्तः बुद्धौ स्थापयितुं शक्नुवन्ति चेत् वरम्, अन्यथा पुस्तिकायां लेखनीयं क्वचित्, इतोपि अधिका स्पष्टता भवति। कथयति, चुरादौ गणसंख्याने इति अदन्तो धातुः, अकारान्तः एषः धातुः भवति, णिच् प्रत्ययः, हेतुमति च इत्यनेन अग्रे पठिष्यते तत्सूत्रम्। अग्रे कथयति, अतो लोपः इत्यनेन सूत्रेण स्थितिः का जायते, गण इ, अत्र प्र इति प्रादिः अपि स्वीकर्तव्यः अस्ति, यतः प्रविगणय्य इति रूपं साधनीयं वर्तते। सम्यक्। अतो लोपः इत्यनेन गण इति धातोः यः णकारोत्तरवर्ती अकारः वर्तते तस्य लोपः क्रियते। किमवशिष्यते, गण इति, गण इ इति, प्रविगणि इति आगतं खलु। कथयति, अल्लोपस्य स्थानिवद्भावात् अत उपधायाः इति वृद्धिर्न। एवं खलु। अत्र प्रकृते यः अल्लोपः वर्तते सः अल्लोपः वस्तुतः परनिमित्तः भवति। तदर्थं एतत् सूत्रम् नाम अतोलोपः इति सूत्रं किं कथयति तद् अस्माभिः अत्र सूक्ष्मतया द्रष्टव्यं भवति। तत् कथयति, अकारान्तस्य आर्धधातुके परे लोपः भवति। नाम अकारान्तं यत्किमपि सद्यः प्रकृते अस्माकं सविधे धातुः वर्तते, तस्य अकारान्तस्य नाम तस्मिन् विद्यमानस्य अकारस्य लोपः भवति। आर्धधातुकसंज्ञकः प्रत्ययः यदा परतः भवति तदा वयं पश्यन्तः स्मः यत् प्रकृते अकारान्तः गण इति धातुः वर्तते, तस्मात् परतः णिच् इति प्रत्ययः विहितः वर्तते, यस्य इकारः अवशिष्यते, चकारस्य इति संज्ञा भवति, णकारस्यापि इति संज्ञा भवति, इ इति अवशिष्यते केवलः, इकारः अवशिष्यते केवलः। ततः तस्य च आर्धधातुकसंज्ञा भवति, आर्धधातुकसंज्ञा वर्तते इति कृत्वा एव गण इत्यत्र णकारोत्तरवर्ती यः अकारः तस्य लोपः भवति। समीचीनं। परनिमित्तः अजादेशः स्थानिवत् स्यात्। एवं खलु। परं निमित्तीकृत्य अयम् अजादेशः जातः वर्तते। अजादेशः कः? लोपः। अचः स्थाने आदेशः अजादेशः, अचः आदेशः अजादेशः, अस्थाने लोपादेशः खलु कृतः वर्तते। अतः अयम् आदेशः स्थानिवत् स्यात्, अवत् स्यात् इत्यर्थः। पूर्वत्वेन दृष्टस्य विधौ कर्तव्ये। प्रकृते पूर्वत्वेन कः विधिः क्रियते? तत्र कथयति, न कः विधिः तत्र प्राप्यमाणः वर्तते इति चेत् अत उपधायाः इत्यनेन वृद्धिः प्राप्यमाणा भवति।
एवं खलु तत्र अकारस्य लोपः यदि स्यात् तर्हि णिचि परतः अत उपधायाः इत्यनेन सूत्रेण गकारोत्तरवर्तीयः अकारः वर्तते धातौ तस्य वृद्धिः स्यात् अर्थात् तस्य अकारस्य स्थाने आ इति आगच्छेत्। यथा पच घञ् इत्यवस्थायां पाच घञ् पाक घञ् पाक घञः अवशिष्यते पाकः इति रूपं सिद्ध्यति खलु। तत्र पकारात् परतः आकारः अत उपधायाः इति सूत्रकारणेन श्रूयते। अन्वाख्यानपक्षे यद्यपि सः तु शब्दः व्याकरणादपि प्राक्तनः तस्य तत्र आकारस्य श्रवणे कारणं व्याकरणं न भवति, परन्तु अन्वाख्यानपक्षे अर्थात् व्युत्पादनपक्षे तु तत्र अत उपधायाः इत्येव कारणं भवति। तर्हि तद्वत् प्रकृते अपि यदि स्थानिवद्भावः न स्यात् एतम् अकारं एतं लोपादेशं यदि वयं स्थानिवद्भावं न प्रापयेम, नाम एतं लोपम् अवत् यदि न कुर्मः तर्हि अत उपधायाः इत्यस्य सूत्रस्य कृते अकारः उपधाभूतः लब्धो भवति वा न वा? यदि तु अयम् अकारः अयं लोपः स्थानिवद्भावेन अत्वं प्राप्नुयात्, अकारत्वम् अकारधर्मं प्राप्नुयात्, तर्हि उपधाभूतः अकारः न लभ्येत। तर्हि उपधायां कः स्यात्? ण ग ण अ अलः अन्त्यात् पूर्वभूतः अ इत्यस्मात् अ इति अन्ते विद्यमानात् पूर्वम् अ इति णवर्णः इति उपधावर्णः। णवर्णस्य तु दीर्घः न भवति, तत्तु व्यञ्जनं, दीर्घस्तु स्वरस्य एव धर्मः वा न वा? अतः तत्र एवं रीत्या स्थानिवद्भावः अत्र आश्रीयते। अतः परस्मिन् पूर्वविधौ इत्यनेन अतः दीर्घो न भवति, सम्यक् तदेव न क्षन्तव्यः, वृद्धिर्न भवति इति एतावत् उक्तं वर्तते। परन्तु अस्माकं विचारः कः अस्ति मुख्यः तमपि बुद्धौ स्थापयामः। मध्यस्थान् विचारान् शृण्वन्तः यदर्थं प्रविगणय्य इत्यस्य रूपसिद्धिः आरब्धा वर्तते तस्य विस्मरणं न भवतु। वयं तु पूर्वस्मादपि विधौ परत्वेन दृष्टस्य नाम पूर्वस्मादपि परत्वेन दृष्टस्य विधौ कर्तव्ये। परनिमित्तः अजादेशः स्थानिवद्भावः भवति इति यः पक्षः तस्य पक्षस्य अनित्यतां सम्पादयन्तः स्मः इत्यपि न विस्मर्तव्यं। समीचीनम्। अस्तु, अग्रे कथयति। ण्यन्तात् क्तोलिपि क्त्वा प्रत्ययः भवति अत्र समानकर्तृकयोः पूर्वकाले इति अग्रे पठिष्यते तत् सूत्रं। कथयति ण्यन्तात् क्तोलिपि अग्रे नाम कृत् प्रकरणे कृत्सु पठिष्यते तत् सूत्रम्। कथयति ण्यन्तात् क्तोलिपि नाम क्तप्रत्ययस्य स्थाने ल्यपि ल्यप् अपि अत्र केन समासेन पूर्वे क्तो ल्यपु यथा प्रकृते गतिसमासः उच्यते प्र इत्यस्य क्त्वान्तेन सह समासो भवति। अतः समासे सति क्त्वा इति प्रत्ययस्य स्थाने ल्यवादेशः भवति। समीचीनं। का स्थितिः जाता? प्र गण् इ या एवं खलु। अग्रे कथयति णिलोपं बाधित्वा णेर्णिटि इत्यनेन णेर्लोपः
प्राप्यमाणः आसीत्। अनिडादौ आर्धातुके पदे णेर्लोपः स्यात् इति तस्य अर्थः। कथयति अणिलोपं बाधित्वा ल्यपिलघुपूर्वात् इति णेरयादेशः। एवं खलु? तत्र वयं अत्र किञ्चित् णेः लोपः येन प्राप्तः भवति तत् सूत्रस्यापि परिचयं प्राप्नुमः। षष्ठाध्यायस्य चतुर्थपादस्य 150 सूत्रं भवति। अणेरनिटौ अणेरनिटि अणेः अनिटि अनिडादौ आर्धधातुके णेर्लोपः स्यात् इति तस्य अर्थः। तत्रैव ल्यपिलघुपूर्वात् इत्यस्यापि परिचयं प्राप्नुमः। तस्मिन्नेव पादे 56 सूत्रं भवति। किं तेन उच्यते? ल्यपि परतः लघुपूर्वात् वर्णात् उत्तरस्य णेः अयादेशः भवति। अत्र अतीव आवश्यकमस्ति, अत्र अवधानं कर्तव्यमस्ति अस्मिन् सूत्रार्थे। अपेक्षितं चेत् पुस्तके लिखन्तु अथवा बुद्धौ स्थापयन्तु, अन्यथा अस्य सूत्रस्य अर्थस्य अस्य सूत्रस्य च प्रकृत उदाहरणे प्रवृत्तिः कथम् इति यदि न ज्ञातं तर्हि समग्रमपि विचारं वयम् अवगन्तुं कदाचिन्न शक्ष्यामः। इदम् अतीव आवश्यकम् अस्ति। किमुच्यते? ल्यपि परतः, पुनः वदन्नस्मि, ल्यपि परतः लघुपूर्वात् वर्णात्। ल्यप् परतः अपेक्षितः, तस्मात् पूर्वं तादृशः वर्णः अपेक्षितः वर्तते यस्मादपि वर्णात् पूर्वं लघुः वर्णः कश्चन स्यात्। लघुः इति धर्मः स्वरस्य धर्मः भवति इत्यपि वयं जानीमः। समीचीनं। लघुपूर्वात् उत्तरस्य णेः अयादेशः भवति। नाम णि यः वर्तते, यस्य इ इति रूपेण श्रवणं प्रकृते जायमानं वर्तते, तस्य अयादेशः भवति। णेः अयादेशः भवति इति उच्यते। समीचीनं। तर्हि प्रकृते पश्यन्तु, अस्माकं सविधे स्थितिः वर्तते नैव, अत्र उपसर्गद्वयं ग्राह्यं। प्रवि गण इ या, अर्थात् त्वास्थाने विहितः ल्यपः या अवशिष्यते। समीचीनम्। अत्र णि कः अर्थात् णिच् कः अर्थात् इ। तस्मात् पूर्वं कः वर्तते? णकारः। अकारस्तु स्थानिवद्भावेन आश्रितः आसीत् इति कृत्वा कुतः उपधा वृद्धिः यथा न स्यात् तदर्थम्। वस्तुतः ततः पूर्वमस्ति कः? णवर्णः। सः णवर्णः लघुपूर्वः अस्ति किं? नाम लघुपूर्वः अस्ति यस्मात् सः लघुपूर्वः। पश्यन्तु, भवन्तः टिप्पणीपुस्तिकायां लिखितवन्तः स्युः, तस्मात् पूर्वं लघुवर्णः कश्चन अस्ति वा इति चेत् अस्ति। कः सः? अकारः। कस्मात् उत्तरवर्ती? गकारोत्तरवर्ती। गकारात् परतः सः अकारः वर्तते, तस्मात् परतः णवर्णः वर्तते। अयञ्च णवर्णः लघुपूर्वः वर्तते। अस्मात् लघुवर्णपूर्वात् णिच् अस्ति, तस्मादपि च परतः ल्यप् अस्ति। यद्यद् अपेक्षितं वर्तते ल्यपि लघुपूर्वात् इत्यस्मै सूत्राय, तत्तत् सर्वमपि अत्र वर्तते। अतः णेः अयादेशः, अर्थात् णिच् यः वर्तते, णि इति णिचः इ इति यः अवशिष्टः वर्तते, तस्य स्थाने अयादेशः। का स्थितिः जायते? वि गण अय या मेलनेन प्रवि गणय या मेलनेन प्रविगणय्य इति। ततः सुप्रत्ययः आगच्छति, तस्य अव्ययादाप्सुपः इत्यनेन लुक् भवति। प्रविगणय्य इति अव्ययम् अस्माकं सविधे भवति उपलब्धम्। त्वाप्रत्ययान्तं ल्यप् प्रत्ययान्तं च भवति अव्ययम् इति च वयं जानीमः एव।
समीचीनं। ततः तत्र इति तु रूपसिद्धिः कृता। अग्रे पश्यन्तु किं कथयति। तां पङ्क्तिं पुनः पठन्नस्मि, या च अवगता अधुनैव अस्माभिः। ण्यन्तात् क्तो ल्यपि णिलोपं बाधित्वा ल्यपि लघुपूर्वात् इति णेरयादेशः। समीचीनम्। अग्रे कथयति। पूर्वस्मात् परस्य विधौ स्थानिवद्भावस्य नित्यत्वे। एवं खलु, यदि पूर्वस्मात् परस्य विधौ यः पक्षः, यत् पक्षान्तरम् अस्माभिः अधुनैव श्रुतं, यदि सः पक्षः नित्यः स्यात्, कथयति विधौ स्थानिवद्भावस्य नित्यत्वे इह ल्यपि लघुपूर्वात् इति णेरयादेशः न स्यात्। वा न वा? एवं खलु, पूर्वस्मादपि अत्र अत्र अग्रे व्याख्यानात् पूर्वम् अत्रैव किञ्चित् मां शृण्वन्तु। यत् पक्षान्तरम् अस्माभिः श्रुतं तेन किमुच्यते? परनिमित्तः अजादेशः स्थानिवत् स्यात् पूर्वस्मात् परत्वेन दृष्टस्य विधौ कर्तव्ये। अर्थात् यः सूत्रार्थः एतावता अस्माभिः अचः परस्मिन् पूर्वविधौ इत्यस्य श्रुतः, तस्य साक्षादत्र वैपरीत्यं वर्तते। एवं खलु। तर्हि अत्र किं स्यात्? यः अकारः वर्तते सः स्थानिवद्भावं समवाप्य तत्र नैव, यः लोपादेशः वर्तते सः स्थानिवद्भावं तत्र प्राप्नोति। अर्थात् अकारः तत्र मध्ये तिष्ठति, णकारोत्तरवर्ती अकारः। तथा चेत् णिच् यः वर्तते तस्मात् पूर्वं तर्हि कः वर्णः भविष्यति? अ, यः स्थानिवद्भावेन तत्र अस्ति। स च अकारः लघुपूर्वः अपेक्षितः। तर्हि पश्यन्तु, किं तस्मात् पूर्वं लघुवर्णः अस्ति कश्चन? नास्ति। कः वर्तते? णकारः अस्ति। ग ण अ। आम्, यदि तु णिचः पूर्वं णकारः एव अस्ति, नाम स्थानिवद्भावेन सः अकारः तत्र नागतः वर्तते। एवं खलु। तदा तु सः वर्णः लघुपूर्वः भवति, सः णकारः। यतोहि तस्मात् णकारात् पूर्वं गकारोत्तरवर्ती अकारः अस्ति यश्च लघुः। अपि च लघुपूर्वः इत्यत्र लघुः पूर्वं यस्मात् इति बहुव्रीहिरेव। लघुश्चासौ पूर्वश्च इति न। एवं खलु। तर्हि तत्र नाम पूर्वस्मादपि विधौ स्थानिवद्भावः यदि स्यात् तर्हि णेः पूर्वम् अत्र अकारः स्यात्। अयं च अकारः लघुपूर्वः न स्यात्, अपि तु णकारपूर्वः स्यात्। तथा यदि स्यात् तर्हि अत्र ल्यपि लघुपूर्वात् इत्यनेन सूत्रेण णेः अयादेश एव न स्यात्। यतः सर्वाणि निमित्तानि न लभ्यन्ते। अपि च अत्रैव किञ्चित् सावधानं भवन्तु। पूर्वम् अत उपधायाः इति वृद्धिनिवृत्त्यर्थम् अस्माभिः स्थानिवद्भावः कृतः, परन्तु सः पूर्वस्मात् विधौ परत्वेन दृष्टस्य, नाम पूर्वस्मात् परत्वेन दृष्टस्य विधौ कर्तव्ये इत्यस्मिन् अर्थेन सः तु स्थानिवद्भावः पूर्वत्वेन दृष्टस्य विधौ कर्तव्ये आसीत्। तस्मिन् पक्षे स्थानिवद्भावः युज्यते, कर्तव्यः चापि। वा न वा? अपि च
तथा चेत् तर्हि तथा चेदेव तत्र अतोपधायाः इत्यनेन उपधावृद्धिः वार्यते। यतः स्थानिवद्भावेन यदा सः अकारः लब्धः भवति ततः तस्मात् पूर्वम् उपधाभूतः अवर्णः न लभ्यते, परन्तु उपधाभूतः णवर्णः तदा भवति। एवं खलु। अतः वृद्धौ कर्तव्यायां पूर्वत्वेन दृष्टस्य विधौ कर्तव्ये इति पक्षमाश्रित्य तु अत्र स्थाने आदेशः स्थानिवद् भवत्येव। परन्तु पूर्वस्मात् परत्वेन दृष्टस्य विधौ कर्तव्ये, अर्थात् पूर्वस्मादपि विधौ स्थानिवद्भावः भवति इति यदि कथयामः तर्हि प्रकृते ल्यपि लघुपूर्वात् इत्यस्मै सूत्राय णेः पूर्वं लघुपूर्वः वर्णः एव न लभ्येत, अपि तु लोपादेशः यः स्थानिवद्भावं प्राप्तवान् वर्तते अथवा प्राप्तवान् स्यात्, एवं खलु। तत्र तर्हि अकारस्य उपस्थित्या, नाम स्थानिवद्भावेन णेः पूर्वम् अकारस्य उपस्थित्या तस्य अकारस्य णकारपूर्वत्वं स्यात्, न तु लघुपूर्वत्वं स्यात्। णकारश्च व्यञ्जनः न लघुः, णकारश्च व्यञ्जनं न लघु, तत्तु व्यञ्जनम् अर्धमात्रा भवति तस्य, तावदेव। एवं किल। अतः अत्रैव समाधानमस्ति। अयं पक्षः अनित्यः। यदि अयं पक्षः अनित्यः अभविष्यत् तर्हि भाष्यकारः प्रकृते ल्यपि लघुपूर्वात् इत्यस्य कथं वा प्रवृत्तिम् अकरिष्यत्। तदा तु प्रविगण इ, नाम तत्र अयादेश एव न भविष्यत्। प्रविगणीय इति रूपं भवति स्म, ह्रस्व इकारयुक्तं। प्रविगणीय तावदेव, वा न वा। यथा अकारस्तु तत्र स्थानिवद्भावेन तावदेव उपतिष्ठते, न तु दृश्यते। लोपस्तु स्थानिवद्भावम् आदाय तत्र उपस्थितः भवति, तावदेव। तथापि भाष्यकारः इ इत्यस्य अयादेशविधानं कृत्वैव ल्यपि लघुपूर्वात् इत्यस्य अत्र प्रवृत्तिं प्रदर्श्यैव प्रविगणय्य इति रूपं प्रायोक्षीत्। तस्य अयं प्रयोगः एव एतं विषयं ज्ञापयति यत् पूर्वस्मात् परत्वेन दृष्टस्यापि विधौ कर्तव्ये स्थानिवद्भावः इति योऽयं पक्षः, अथवा इति यदिदं पक्षान्तरं तन्ननित्यं, तस्य अनित्यत्वं वर्तते। अर्थात् लक्ष्यमादाय एव प्रवृत्तिः। लक्ष्यं किं तत्तु महाभाष्ये स्फुटीभवति। सद्यः लक्ष्यविषये नोक्तं वर्तते। एवमपि भवितुमर्हति कदाचित् अयं पक्षः सर्वथा निराकृतः स्यात्, सः तु विषयः उद्ग्रन्थस्थः, अथवा कदाचित् व्याख्याता अग्रे वदिष्यति, द्रक्ष्यामः। परन्तु सद्यः एतावद् भवतु। अयं पक्षः अनित्यः, नित्यः नास्ति। तदेव पुनः पश्यन्तु। पूर्वस्मादपि परस्य विधौ स्थानिवद्भावस्य नित्यत्वे इह ल्यपि लघुपूर्वात् इति णेरयादेशः न स्यात् इत्युच्यते। अग्रे गच्छामः। किं कथयति? लोपस्थानिभूतात् अतः पूर्वस्मात्। लोपस्य स्थानिभूतः यः वर्तते अकारः, तस्मात् अकारात् पूर्वस्मात् परस्य णेः अयादेशविधौ अल्लोपस्य स्थानिवद्भावे सति, नाम अकारः अल्लोपः यः तत्र जातः वर्तते तस्य स्थानिवद्भावे सति, नाम अधर्मातिदेशे, अकारधर्मातिदेशे सति अता व्यवहितत्वेन
नाम तदेव अकारेण मध्ये व्यवधाने सति व्यवहितत्वेन णेर्लघुपूर्वात् णकारात् परत्वाभावात् इति। णेः पूर्वं यः वर्णः वर्तते णकारः तस्य लघुपूर्वत्वं न लभ्येत, अपि तु तस्य स्थानिवद्भावमाश्रित्य लब्धः यः अकारः वर्तते तस्य णकारपूर्वत्वं स्यात्। अपेक्षितं किं? णकारस्य लघुपूर्वत्वम् अपेक्षितं वर्तते। णकारात् परत्वाभावात् नाम ततः परतः णिः न लभ्यते। णेः सकाशात् लब्धः यः इकारः सः ततः परतः न लभ्येत, अतः प्रविगणय्य इति रूपं न सिद्ध्येत्। तथापि भाष्यकारेण प्रविगणय्य इति प्रयोगः कृतः, सोऽयं प्रयोग एव अत्र ज्ञापकः भवति यत् पूर्वत्वेन परत्वस्यापि दृष्टस्य विधौ कर्तव्ये स्थानिवद्भावः भवति इति यदिदं पक्षान्तरं तदनित्यम्, अर्थात् तत् अनित्यम् इत्यर्थः। समीचीनम्। अग्रे कथयति तस्मात् अचः परस्मिन् इत्यत्र पूर्वस्मात् परस्य विधौ स्थानिवद्भावस्य अनित्यत्वं विज्ञायते। नाम इदमनित्यत्वं स्वयं भाष्यकृता प्रविगणय्य इति प्रयोगं कृत्वा विज्ञापितं वर्तते। यद्यपि अयम् इदं पक्षान्तरम् अनित्यम् इति कदाचित् वैखर्यानोपि नापि उक्तं स्यात्, तर्हि अपि तस्य अनित्यत्वं भाष्यप्रयोगसामर्थ्यात् ज्ञायते। यदि नित्यत्वं स्यात् तर्हि प्रविगणय्य इत्यत्र अयादेशोऽपि न सम्भवेत् इति भावः। समीचीनम्। इति एकं कारणं दर्शितं। पूर्वत्वेन विधौ स्थानिवद्भावः न सर्वात्मना भवति, नाम तस्य नित्यत्वं नास्ति इत्यत्र एकं कारणं दर्शितम्। अपरमपि कारणं तत्र दर्श्यमानं वर्तते। प्रथमं कारणं भवद्भिः गृहीतं स्यादिति चिन्तयामि। गृहीतं चेत् द्वितीयं कारणमपि आलोडयामः। सरलमस्ति, सोपानशः स्टेप् बै स्टेप् इति यदुच्यते। यदि पठेम तर्हि तस्य नूनमेव अवगमनं भवति। कथयति एवञ्च इति उक्त्वा, नाम अपि च, नाम एवञ्च नाम एवमेव अन्योपि कश्चन विचारः अत्र अस्य विचारस्य अनित्यत्वसम्पादनाय अस्माभिः उपस्थाप्यते इति भावः। कथयति एवञ्च गोशब्दात् सम्बुद्धौ, प्रयोगः साधनीयः अस्ति अस्माभिः, हे गौः। समीचीनं। कथयति गोशब्दात् सम्बुद्धौ, सम्बुद्धिः कस्य संज्ञा पठिता अस्माभिः? एकवचनं सम्बुद्धिः, नाम सुप्रत्ययः यः वर्तते, प्रथमायाः एकवचनं सम्बुद्धिसंज्ञकं भवति इति हे राम इत्यादौ पठितं। समीचीनं। कथ्यते एवञ्च गोशब्दात् सम्बुद्धौ ओतोणित्वे, नाम तत्र गो इत्यत्र गकारोत्तरवर्ती यः ओकारः वर्तते, तस्मात् परतः यः सुप्रत्ययः वर्तते तस्मिन् तस्य णित्वम् उच्यते, णित्वद्भावः तत्र प्रतिपाद्यते। णित्वे हे गौरिति सिद्ध्यति इति। एवं खलु सूत्रं भवति गोतो णित् इति। तस्य अत्रत्य विचारस्य अवगमनाय तस्यापि सूत्रार्थः अस्माभिः सम्यक्तया बुद्धौ स्थापनीयः भवेत्। गोशब्दात् परं सर्वनामस्थानं णित् भवति इति तस्य अर्थः। सर्वनामस्थानसंज्ञा च अस्माभिः सद्य एव पठिता सुडनपुंसकस्य इत्यत्र।
एवं खलु। तर्हि गोशब्दात् परतः एते पञ्चप्रत्ययाः सु औजसम् औट् इति। गोशब्दश्च नपुंसकलिङ्गे न भवति, स्त्रीलिङ्गे पुल्लिङ्गे च भवति, समानरूपेण एव एतेषाम् अत्र सर्वासु विभक्तिषु रूपाणि भवन्ति, सदृशतया एव सदृशतयैव। समीचीनं। तर्हि प्रकृते गोतोणित्यनेन गोशब्दात् परतः सुप्रत्ययः विहितः सम्बोधने, एवं खलु। तस्य णिद्वद्भावः गोतोणित्यनेन तदेव कथयन्नस्ति। गोशब्दात् सम्बुद्धौ ओतोणित्वे, नाम गोशब्दे यः ओकारः वर्तते तस्मात् परतः यः सुप्रत्ययः तस्य णित्वे वृद्धौ, वृद्धिः भवति केन, अचौं णिति। गो इत्यत्र यः ओकारः तस्य स्थाने औ इति वर्णः भवति, एवं खलु। णित्वे वृद्धौ गौ स्, हे गौरिति सिद्ध्यति। सु इत्यस्य स भवति, तस्य सस्य प्रत्ययविसर्गे सति हे गौः इति सम्बोधने भवति। अत्र सम्बुद्धेर्लोपस्तु न भवति, यतः एङः एङ् ह्रस्वात् सम्बुद्धौ, एवम् एङः अपि परत्वम् अस्य सम्बुद्धेर्नास्ति, एवं खलु। अपि च ह्रस्वादपि परत्वम् अस्य सम्बुद्धेः अस्याः सम्बुद्धेः नास्ति, एवं किल। तत्र गोसु, नाम गोसु इत्यवस्थायां यद्यपि एङः परत्वं वर्तते अस्य कस्य, सु इत्यस्य, अतः एङ्ह्रस्वासम्बुद्धिः अत्र प्राप्यमाणः भवति लोपं कर्तुं, परन्तु एङ्ह्रस्वासम्बुद्धिः इत्यतः पूर्वमेव अत्र गोतोणित्यनेन णिद्वद्भावः भवति, वृद्धिश्च भवति। वृद्धौ जातायां तु औकारः यदा लब्धः भवति सः औकारः एङिनान्तर्भवति, न च सः ह्रस्वः, अतः एङ्ह्रस्वासम्बुद्धेः इत्यनेन सोर्लोपोऽपि न भवति इति भावः। विस्तरेण गोशब्दपठनवेलायाम् इतोपि अस्माभिः चर्चयिष्यते। गोशब्दगताः विशेषाः अग्रे द्रक्ष्यन्ते। सद्यस्तावत् अत्र अपेक्षितां प्रक्रियामादाय अग्रे गच्छामः। कथयति हे गौरिति सिद्ध्यति, अस्तु, रूपसिद्धिः जाता। कथयति अन्यथा औकारस्य स्थानीभूतात् ओकारात् पूर्वः यः गकारः, आम्, तर्हि अत्र स्थानीकः, वृद्धिप्रसङ्गे स्थानीकः, वृद्धिप्रसङ्गे स्थानी ओकारः, यस्य स्थाने औ इति वृद्धिरादेशः कृतः, अर्थात् औ इति आदेशः कृतः, स्थानीकः ओ, वृद्धिवर्णः कः, औ, सः आदेशः, स्थानीकः ओ, आदेशः कः, औ इति। समीचीनं। कथयति अन्यथा औकारस्य स्थानीभूतात् ओकारात् पूर्वः, स्थानीभूतः ओकारः, गो इत्यत्र ओकारः वर्तते, तस्मात् पूर्वः कः वर्तते, गकारः वर्तते। कथयति पूर्वः यः गकारः तस्मात् परस्याः सम्बुद्धेः लोपविधौ, सम्बुद्धेः लोपः खलु कर्तव्यः, लोपविधिः खलु भवति तत्र, कः, एङ्ह्रस्वात् सम्बुद्धेः स्थानिवद्भावे ओकारात् एङः परत्वात्, नाम ओ इति स्थानिवद्भावं प्राप्नुयात्। कथम्, अचः परस्मिन् पूर्वविधौ इत्यनेन तत्रापि कं पक्षमाश्रित्य, पूर्वस्मात् परत्वेन दृष्टस्य विधौ कर्तव्ये इति पक्षमाश्रित्य। समीचीनम्। ओकारात् एङः परत्वात् सम्बुद्धिलोपः स्यात् इति शब्देन्दुशेखरे स्पष्टम्। किमपि नास्ति, यतः प्रवीणय्य इत्यत्र विचारः तद्वदेव अत्र विचारः वर्तते। परनिमित्तः अजादेशः स्थानिवत् स्यात्, प्रकृते कथयन्नस्मि, सुप्रत्ययं निमित्तीकृत्य अजादेशः, नाम ओ स्थाने जातः औ इति आदेशः स्थानिवत् स्यात्, ओवत् स्यात्, पूर्वस्मात् परस्य विधौ कर्तव्ये। पूर्वः कः,
गो इत्यत्र वर्तते गकारः, तस्मात् परतः नाम ओ सहितः गकारः गो इति, गोतोणिति इति अतः उक्तं खलु तत्र नाम ओकारसहित ग वर्णात् परतः नाम गो इत्यस्मात् परतः सु इत्यस्य विधौ कर्तव्यः। कः विधिः प्राप्यमाणः भवति? एङ् सम्बुद्धेः इति। तथा चेत् हे गौः इति रूपं न स्यात्, हे गौ इति अनिष्टं रूपं स्यात्। एवं खलु। तर्हि व्यवह्रियते तु हे गौः। यदि अयं पक्षः नित्यः स्यात् तर्हि सम्बोधने इष्टं रूपं हे गौः इति न लभ्येत, हे गौ इति लभ्येत। अतः एतादृश्यः अनिष्टताः अपि एतस्य पक्षस्य नित्यत्वाश्रयणेन लभ्यमानाः भवन्ति। अतः ता इमा अनिष्टताः यथा न लभ्येरं तदर्थम् अयं पक्षः अनित्यः वर्तते इत्येव वक्तव्यम्। न चोच्यते, परन्तु शास्त्रप्रामाण्यं पुरस्कृत्य प्रतिपाद्यते इति भावः। तत्र च महाभाष्यकारस्य महर्षेः पतञ्जलेः प्रविगणय्या इति प्रयोग एव अस्माकं सविधे प्रबलं प्रमाणं भवति। समीचीनम्। एवञ्च अयं कश्चन विशेषः अस्य पक्षान्तरस्य अनित्यत्वसम्पादने व्याख्यात्रा अस्माकं कृते उक्तः इति अवगतश्चेत् तर्हि तु महानेव विशेषः। नापि अवगतः तर्हि श्रवणसंस्कारबलात् तत्र कदाचित् भविष्यत्यनेन किमपि प्रयोजनं नूनमेव इति निश्चयेन तत्र अस्माभिः विश्वसनीयम्। समीचीनं। तदेव अग्रे कथयति अड्व्यवाये इत्येवेति मूले उक्तं खलु। अड्व्यवायेऽपि इत्येवात्रणत्वम्। नाम तत्र यदि एतं पक्षं स्वीकुर्मः अत्र तर्हि अपि अनित्यः अयं पक्षः इत्युक्तमेव। नाम तथापि यदि एतं पक्षमत्र स्वीकुर्मः तथापि चिन्तायाः विषय एव नास्ति। अट्कुवाङ्मनं व्यवायेऽपि इत्यनेन एव सूत्रेण तत्र अस्माभिः णत्वं वक्तुं शक्यते इति। एवं खलु। तथापि यूष्णः इति प्रयोगस्तु सेत्स्यति एव, तत्र तु णत्वं भविष्यत्येव। तर्हि तदेव मया पूर्वमपि उक्तमासीत्, यद्येवं पक्षान्तरस्य नित्यत्वं वा अनित्यत्वं वा अथवा तस्य अत्र प्रवृत्तिम् इति मन्यामहे तर्हि अपि अट्कुवाङ्मनम् इत्यनेन एव णत्वं भवितुमर्हति। तर्हि रसाभ्यां नोणः समानपद इत्यस्य सूत्रस्य प्रयोजनं किम् तदग्रे कथयन्नस्ति। षात् अव्यवहितपरस्य नस्य णत्वविधौ उदाहरणं तु पुष्णात् इति बोध्यम् इति। एवं खलु। पुष्णाति तर्हि तत्रापि आपत्तिः प्रकट्यते। पुष्णाति इत्यत्र प्रयोगे भवन्तः द्रष्टुं शक्नुवन्ति। पुष् न, तत्र न इति विकरणप्रत्ययः भवति। न इति क्र्यादिभ्यश्च न, प्रायः पुष धातुः एषः, तस्मात् न प्रत्ययः विकरणप्रत्ययः। सः मूलावस्थायां न इत्येवमेव श्रूयते, तस्य णत्वम् अत्र विधीयते। एवं खलु। तदेव रसाभ्यां नोणः समानपदे इत्यनेन। अग्रे कथयति वस्तुतस्तु तत्रापि ष्टुत्वेन एव सिद्धे। पश्यन्तु, पुष्णाति इति रूपं यदि
तर्हि ष्टुत्वेनैव णत्वं भवितुमर्हति खलु। स्तोः ष्टुना ष्टुः। स्तोः स्थाने ष्टुना योगे ष्टुत्वं भवति। स्तुः कः अत्र इति चेत् तकारः नकारः तवर्गपञ्चमः, तस्य स्थाने ष्टोः अर्थात् टवर्गस्य तत्र पञ्चमः वर्णः णकारः आगच्छति, नाम ष्टुत्वेनैव णकारः लप्स्यते। किमर्थमेतेन तत्र णत्वं वक्तव्यं वा न वा? तदेव तत्र उच्यते। वस्तुस्तु तत्रापि ष्टुत्वेन एव सिद्धे षग्ग्रहणम् उत्तरार्थम् नाम अट्कुवाङ्मं व्यवायेति इति सूत्रार्थम् इति स्पष्टम् आकरे इति आकरग्रन्थे स्पष्टम्। आकरग्रन्थः महाभाष्यम् इति तत्र स्पष्टं कृतं वर्तते। अतः रसाभ्यां नोणः समानपदे इति यदिदं सूत्रं तत्सूत्रं व्यर्थं तु नास्ति। यदि तत् पृथक्तया न कर्तव्यं तर्हि तस्य यानि यानि उदाहरणानि तानि सर्वाणि अपि प्रकारान्तरेण सिद्ध्यन्ति इति यदि अस्ति तर्हि रसाभ्यां नोणः समानपदे अट्कुवाङ्मं व्यवायेपि इति वा वक्तव्यं भवति स्म। तत्र तस्य अपेक्षा वर्तते एव। अतः उत्तरार्थं वा एतस्य सूत्रस्य अपेक्षा अवगन्तव्या, परन्तु सूत्रस्य अपेक्षा तु वर्तते एव। सूत्रमिदं नैव निरर्थकम् इति भावः। एवं किल। अग्रे इदानीं तर्हि एतावता अस्माभिः यूषण इति रूपं साधितं वर्तते, परन्तु इतोपि अत्र केचन विचाराः वर्तन्ते। एतमेव उदाहरणमादाय अन्यानपि कांश्चन विचारान् अत्र उपस्थापयन् वर्तते। अन्येषां विचाराणाम् उपस्थापनं प्रकृते यः प्रसङ्गः अस्माभिः स्वीकृतः वर्तते तस्य प्रसङ्गस्य आरम्भव्याजेन क्रियमाणं वर्तते उपस्थापनम्। अग्रे व्याख्यात्र कथयति, व्याख्यात्रापि ग्रन्थकारेणापि कथयति, नन्वल्लोपस्य णत्वे कर्तव्ये एवं खलु। नाम प्रकृते यः अल्लोपः वर्तते क्व यूषन् अस् अर्थात् शसः सकाशाल्लब्धः अस्, तत्र तदेव अल्लोपो नः इत्यनेन अकारस्य लोपः खलु कृतः। तस्य अल्लोपस्य णत्वे कर्तव्ये कथं स्थानिवद्भावः इत्युच्यते। नाम स्थानिवद्भावः कथं वा स्यात्, इदानीं पुनः तत्र कश्चन आक्षेपः स्थाप्यमानः वर्तते। परन्तु तद्व्याजेन काचित् व्यवस्था अपेक्षिताः अन्याः व्यवस्थापि बोधयन्नस्ति इति मया उक्तमेव। कुतः आशङ्क्यते इति चेत् कथयति अग्रे, पूर्वत्रासिद्धेन स्थानिवत् इति निषेधात्। पूर्वत्रासिद्धे स्थानिवद्भावो न भवति भोः, एवं किल। तत्र मूलेव वार्तिकं च पठ्यते, अग्रे वदिष्यति, कथयति अग्रे, अणत्वस्य पूर्वत्रासिद्धीयत्वादित्यदाह। अणत्वविधानं यदिदं वर्तते एवं खलु। तत् त्रिपाद्यां वर्तते, पूर्वत्रासिद्धीयकाण्डे वर्तते, अथवा पूर्वत्रासिद्धकाण्डे अथवा असिद्धकाण्डे वर्तते एवं खलु। अत्र तु स्थानिवद्भावः एव न भवति इति एतेन वार्तिकेन उच्यते। वार्तिकं किं वर्तते, पूर्वत्रासिद्धेन स्थानिवत्। तर्हि कथं वा भवता एतावता सुदीर्घं शीर्षासनं कृतम् एवं खलु इति चेत् तद् सुदीर्घं शीर्षासनं व्यर्थं न, तदारोग्याय एव वर्तते। कथमारोग्याय वर्तते
इति तु अग्रिमे पाठे ज्ञास्यते। अद्यतनपाठस्तावत् अत्रैव उपसंह्रियते। एतं पूर्वपक्षं बुद्धौ स्थापयेम, अग्रिमपाठाय च सिद्धाः स्याम। मुनित्रयं नमस्कृत्य वृत्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च अजन्तपुल्लिङ्गप्रकरणस्यास्य अस्माकं क्रमे 25 पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।